व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविषदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः यथा जानन्ति साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य तृतीयपादस्य व्याख्यानं प्रचलति। अद्य पूर्वं यत् सूत्रं वर्तते यस्य व्याख्यानं भवति तत् सूत्रमस्ति। तत्र प्रैषात् सर्ग प्राप्त कालेषु कृत्याश्च एतस्य सूत्रस्य विषये तावत् कीदृशं चिन्तनमस्ति एव अत्र पूर्वं तावत् काशिका ग्रन्थदृष्ट्या विचारयामः। अत्र प्रैषः अतिसर्गः प्राप्तकालः इति प्रैषात् सर्ग प्राप्तकालाः तेषु प्रैषात् सर्ग प्राप्तकालेषु एवं द्वन्द्व समासः। प्रैष इति शब्दस्य कः अर्थः, अतिसर्ग इति शब्दस्य कः अर्थः, प्राप्तकाल इति शब्दस्य कश्च अर्थः इति विषये पूर्वं चिन्तनमस्ति। अत्र प्रैषः नाम प्रेषणं, यत्र कुत्रापि प्रेषणं तत्र प्रैष इति पदेन उच्यते। अतिसर्गः इत्यस्य तात्पर्यं वर्तते कामचाराभ्यनुज्ञानं, कामचारस्य अभ्यनुज्ञानमेव तत्र अतिसर्गः। एवमेव प्राप्तकालः इत्यस्य तात्पर्यं वर्तते निमित्तभूतस्य कालस्य अवसरः प्राप्तकालः इति उच्यते। तो एवं एतेषु अर्थेषु विद्यमानः यः धातुः तस्मात् धातोः कृत्यसंज्ञकाः प्रत्ययाः भवन्ति। अनेन एतत्सूत्रं तत्र कृतप्रत्ययानां कृते वर्तते, यतोहि यत्र च इति शब्दोऽपि सूत्रे अस्ति कृत्याश्च इत्येवं रूपेण, अतः चकारात् लोट् लकारस्यापि विधानं भवति। यथा अत्र प्रयोगः अत्र दत्तः वर्तते काशिकाग्रन्थे, भवता कटः करणीयः। अत्र अनियर प्रत्ययः वर्तते। अत्र कामचारानुज्ञा इति विषयः वर्तते। कर्तव्यः कार्यः कृत्यः कार्यः एवं रूपेण अत्र कर्तव्यः इत्यत्र तव्यत् प्रत्ययः, कृत्यः इत्यत्र क्यप प्रत्ययः, कार्यः इत्यत्र ण्यत् प्रत्ययः। लोटः अपि भवति इत्युक्ते करोतु कटं भवान् इह प्रेषितः, करोतु भवान् कटम् अतिसृष्टः, करोतु भवान् कटं भवतः प्राप्तकालः कटकर्मे। एवं त्रिषु विषयेषु अत्र एते उदाहरण विशेषाः अत्र प्रयुक्ताः वर्तन्ते। अत्र कश्चन भूयः विचारः भवति, किमर्थं प्रैषादिषु कृत्याः क्रियन्ते। यत्र भावकर्मणोः कृत्यप्रत्ययाः पूर्वम् उक्ताः वर्तन्ते, तत्रापि सामान्येन भूतकाले एव तेषां प्रयोगः भवति। तयोरेव कृत्यक्तखलर्थः इत्युक्ते तत्र कर्तृकर्मणोः एवं रूपेण प्रयोगः भवति। किमर्थं प्रैषादिस्कृत्याः विधीयन्ते, न सामान्येन भावकर्मणोर्विहिता एव ते प्रैषादिषु अन्यत्र भविष्यन्ति इति विचारः अत्र आगतः। अर्थात् किमर्थं प्रैषादिकृत्याः विधीयन्ते, न सामान्येन भावकर्मणो विहिता एव, यतोहि तत्र भावकर्मणो सामान्येन विहिताः, ते प्रैषादिषु अन्यत्र च भविष्यन्ति। प्रैषादिष्वपि अर्थेषु एते भवितुमर्हन्ति भविष्यन्ति,
विशेष विहितेन अनेन लोटा बाध्यन्ते। विशेष विहितेन अनेन तत्र लोटा बाध्यन्ते लोट लकारेण एतेषां बाधा स्यात्। वासरूप विधिना भविष्यन्ति तर्हि तत्र प्रश्नः भवति, वासरूप विधिना तत्र भविष्यन्ति यतो हि वासरूपो स्त्रियाम् अत्र विकल्पेन बाधकः भवति प्रत्ययः स्वस्य अपवाद तत्र उत्सर्गस्य। एवं तर्हि ज्ञापयति स्त्र्यधिकारात् परेण वासरूप विधिर् न अवश्यं भवति। अर्थात यत् वासरूप विधिना अपि लोट्लकारस्य संप्राप्तेः दर्शनात् अत्र विशेष विधानं यत्र वर्तते तेन ज्ञायते स्त्र्यधिकारात् परेण वासरूप विधिर् तत्र अवश्य रूपेण न स्वीकृता। अर्थात क्वचित् इष्टस्थले स्वीकृते क्वचित् इष्टस्थले न स्वीकृते इत्यर्थः। अग्रे तत्र काशिकाकारः व्याख्याति विधि प्रैषयोः को विशेषः। विधि विषय और प्रैषय तो विधि निमंत्रणां मंत्रणाधीष्ट विधि अभिप्रेरणं प्रैषा प्रेषणं नाम प्रेरणा रूपं वे प्रेषणं भवति। तर्हि पृथक्तया उभयोः यद् ग्रहणं वर्तते तत्र कः विशेषः एतस्मिन् विषये कथयन्ति केचन। केचित् आहुः अज्ञात ज्ञापनं विधिः प्रेषणं प्रैषः। यह तत्र यह यद् अज्ञातं वर्तते तस्य यद् ज्ञापनं कथनं सः विधिः। केवलं प्रेषण विषये एव प्रेषः इति तत्र प्रयोगः भवति। एवं रूपेण एतस्य सूत्रस्य व्याख्यानं भगवता तत्र काशिकाकारेण विहितं वर्तते। अधुना भाष्यदृष्ट्या वयं विचारयामः किमर्थं प्रेषादिषु अर्थेषु कृत्याः विधीयन्ते न अविशेषण विहिताः कृत्यास्ते प्रेषादिषु भविष्यन्ति अन्यत्र च इति भाष्यकारः वक्ति। अर्थात प्रेषादिषु अर्थेषु ये कृत्य प्रत्ययाः अनेन सूत्रेण विधीयन्ते न अविशेषेण विहिताः कृत्याः ते प्रत्ययाः अविशेषेण न विहिताः। अतः ते प्रेषादिषु भविष्यन्ति अन्यत्र च। यदा यदा अविशेषेण न विहिताः विशेषेण विहिताः वर्तन्ते तर्हि ते प्रत्ययाः प्रेषादिषु अपि भविष्यन्ति अन्यत्रापि भविष्यन्ति। अत्र तात्पर्यं किम् अस्ति? यदा विशेषेण विहिताः स्युः तर्हि तस्मिन्नेव अर्थेषु यस्मिन् अर्थे ते विहिताः। यद्यपि भावकर्मणो ते विधीयन्ते किन्तु भावकर्मणो इत्यत्र भावकर्म इति तत्र भिन्न विषयः, प्रेषादिषु इति भिन्न विषयः। प्रेषादिश तत्र यतो हि सम्पन्नः यः प्रयोगः तेन प्रेषादि अर्थाः कथिताः भवेयुः, तत्र भावः अपि स्यात् तेन रूपेण। अविशेषेण न अविशेषेण विहिताः कृत्याः ते विशेषेण विहिताः वर्तन्ते। अतः सामान्येन यदा तेषां विधानं नास्ति तर्हि तत्र भावकर्मणोः अर्थयोः अपि ते प्रत्ययाः स्युः अन्यत्रापि स्युः इति तात्पर्यं वर्तते। तर्हि प्रेषादिषु अर्थेषु भिन्नतया व्याख्यानस्य आवश्यकता नास्ति। तेनैव विधिना तेषाम् अपि तथैव विधानं भवितुमर्हेत् इति कथनस्य आशयः भाष्यकारस्य। एतस्मिन् विषये तत्र वार्तिककारः कथयति प्रेषादिषु कृत्यानां वचनं नियमार्थं। प्रेषादिषु अर्थेषु कृत्य प्रत्ययानां यद् विधानम् अत्र कृतं वर्तते तर्हि यत् तद् वचनं तत्र नियमार्थमत्र वर्तते। प्रेषादिषु कृत्यानां वचनं क्रियते किं प्रयोजनं? नियमार्थं। तत्र नियमः कथं स्यात्, कथं तत्र नियमाकारः इति विषयेपि कश्चन प्रश्नः भवति। तत्र उच्यते नियमार्थः अयम् आरम्भः प्रेषादिष्वेव कृत्या यथा स्युः। कृत्य प्रत्ययाः यत्र यत्र भवन्ति ते सर्वे प्रत्ययाः प्रेषादिषु अर्थेषु एव स्युः, अन्यत्र न स्युः। तत्र पुनः विचारः भवति प्रेषादिषु कृत्यानां वचनं नियमार्थम् इति चेत् तत् अनिष्टम् इति वार्तिककारः वक्ति। अर्थात् प्रेषादिषु कृत्यानां कृत्यसंज्ञकानां प्रत्ययानां विषये चेत् वचनं नियमार्थम् इति भवान्
कथयति तर्हि तत् अनिष्टं प्राप्नोति। किम् अनिष्टं प्राप्नोति? उच्यते न हि प्रेषादिषु अर्थेषु एव कृत्याः इष्यन्ते किन्तर्हि अविशेषेण इष्यन्ते। अर्थात् कृत्य प्रत्ययः केवलं प्रेषादिषु अर्थेषु नैव इष्यन्ते, तद्भिन्नेष्वपि अर्थेषु तेषां विधानं दृश्यते। तर्हि केवलं यदेतन्नियमः स्यात् यत् प्रेषादिष्वेव अर्थेषु एतेषां कृत्यसंज्ञकानां प्रत्ययानां विधानं भवति तर्हि अनिष्टापत्तिः स्यात्। यतो हि बहवः एवं भूताः प्रयोगाः यत्र प्रेषादि अर्थाः तत्र द्योत्याः न भवन्ति, वाच्याः न भवन्ति, किन्तु तेषां कृत्यप्रत्ययान्तानां शब्दानां प्रयोगः दृश्यते। अतएव अत्र भाष्यकारः कथयति, किं कथयति? यत् न हि प्रेषादिषु अर्थेषु कृत्याः इष्यन्ते किन्तर्हि अविशेषेण इष्यन्ते। अविशेषेण नाम सामान्येन। यदा तत्र वुसोपेन्ध्यं तृणोपेन्ध्यं घनघात्यम् एवं रूपेण अत्र प्रयोगः अत्र कृतः वर्तन्ते। यथा वुसोपेन्ध्यं तृणोपेन्ध्यं घनघात्यम्, अत्र तत्र भिन्नः अर्थः अपि सामान्येन अत्र वर्तते। प्रेषादि से तत्र व्यतिरिक्तः कश्चन अर्थः एतेभ्यः प्रयोगेभ्यः दृश्यते, एतैः प्रयोगैः दृश्यते। विद्यार्थं तु स्त्रियः प्राग् इति वचनात्। विद्यार्थम् उच्यते तर्हि स्त्रियः प्राक् इति भवति। विद्यार्थं तु प्रेषादिषु कृत्यानां वचनम् अयं प्रेषादिषु लोड विधीयते स विशेष विहितः सामान्य विहितान् कृत्यान् बाधते। अत्र उच्यते विद्यार्थं तु प्रेषादि कृत्यानां वचनम्। अत्र प्रेषादि कृत्यानां तत्र विधानं विध्यर्थं वर्तते। अयं प्रेषादिषु अर्थेषु यह लोड विधीयते स विशेष विहितः। तो सामान्य विहितान् कृत्य प्रत्ययान् अत्र विशेष विहिता लोट बाधते। वासरूप रूपेण कृत्या अपि भविष्यन्ति। यदा सामान्य विहितान् कृत्य प्रत्ययान् प्रेषादि से लोट तत्र विधीयते सह विशेष विहितः सामान्य विहितान् कृत्य प्रत्ययान् बाधते। तो वासरूपेण विधिना कृत्य प्रत्ययः अपि स्युः, अथ च तत्र लोट प्रत्ययः अपि स्यात्। तर्हि का हानिः? विशेष रूपेण अत्र लोट कथनस्य का आवश्यकता वर्तते? उच्यते न स्युः। किं कारणं? स्त्रियः प्राग् इति वचनात्। अर्थात् वासरूप स्त्रियाम् इति यः विधिः वर्तते, अत्र विधिः किं नाम एतत् सूत्रं वर्तते। तत्र वासरूप स्त्रियां तत्र परिभाषा सूत्रं स्त्रियः प्राग् इति वचनात् तस्य अत्र प्रयोगः न भवति। प्राक् स्त्रियां वासरूपः, अर्थात् स्त्रियां व्यक्तिन इत्यधिकारात् प्राक् एव वासरूपो स्त्रियाम् इति विधिः इति शास्त्रं तत्र नियमनं विदधाति, इतः पश्चात् न विदधाति इत्यर्थः। एवं रूपेण एतस्य सूत्रस्य प्रेषातिसर्गेषु प्रेषातिसर्ग प्राप्त कालेषु कृत्याश्च इति सूत्रस्य व्याख्यानम् अत्र विहितं वर्तते। अग्रे तावत् सूत्रमस्ति काल समय वेलासु तुमुन् इति सूत्रमस्ति। एतस्य सूत्रस्य व्याख्यानं काशिकाकारः विदधाति। कालादिषूपपदेषु धातोस्तुमन् प्रत्ययो भवति। अर्थात् काल समय वेला एते शब्दाः यदा उपपदत्वेन स्युः तदा धातोः तुमन् प्रत्ययः भवति। तथा कालो भोक्तुं वेला भोक्तुं समयः भोक्तुं एवं रूपेण एतस्य प्रयोगाः भवन्ति। इह कस्मात् न भवति कालः पचति भूतानि इति तत्र कथम् अत्र अयं प्रयोगः न जातः इति प्रश्नः। तत्र समाहितवान् काशिकाकारः प्रैषादिग्रहणम् इह अभिसंबध्यते। अर्थात् यत्र प्रैषः इत्यर्थः अतिसर्गः इत्यर्थः प्राप्तकालः इत्यर्थः
यत्र गम्यमानः भवति वाच्यः भवति तस्मिन् विषये तत्र काल शब्दस्य समय शब्दस्य वेला शब्दस्य एतेषां शब्दानां एतेषु शब्देषु उपपदेषु सत्सु अत्र धातोः तोन् प्रत्ययः भवति। कालः पचति भूतानि अत्र यद्यपि काल शब्दस्य प्रयोगः वर्तते पच धातोः तथापि अत्र तत्र यः पचति इत्यत्र न तु प्रैषः अर्थः न तु अतिसर्गः न तु प्रातःकालः न कश्चन तत्र एते अर्थाः अत्र गम्यन्ते इति कृत्वा अत्र तुमुन् प्रत्ययः न भवति। कालः पचति भूतानि इत्येव प्रयोगः सञ्जायते। एवं रूपेण एतस्य समाधानम् अत्र दत्तं वर्तते। इह कस्मात् न भवति कालो भोजनस्य, अत्र तु प्राप्तकालः अस्ति तो कालो भोजनस्य इत्यत्र कथं न भवति उच्यते वासरूपेण ल्युडपि भवति। अर्थात् अत्र यथा तुमुन् प्रत्ययः भवति तथैव अत्र वासरूप विधिना अत्र ल्युट् प्रत्ययोपि भवति। अतः कालो भोजनस्य एवं रूपेण अत्र न सञ्जातम्। इत्थम् अनयोः सूत्रयोः नारायण एतस्य सूत्रस्य अर्थात् कालसमयवेलासु तुमुन् इति सूत्रस्य व्याख्यानम् अत्र काशिकाग्रन्थे भीतम्। अधुना भाष्यदृष्ट्या एतस्य सूत्रस्य विषये वयं विचारं कुर्मः। भाष्यकारः कथयति प्रथमान्तेषु इति तत्र पूर्वं वार्तिकमस्ति। अर्थात् प्रथमान्तेषु इति वक्तव्यम्। प्रथमान्तेषु इति कथनीयं करणीयं। प्रश्नः भवति प्रथमान्तेषु कालसमयवेलासु प्रथमान्तेषु तुमुन् अर्थात् प्रथमान्ताः कालसमयवेला शब्दाः यदा प्रयुक्ताः स्युः उपपदत्वेन तदा तेषु उपपदेषु सत्सु धातोः तुमुन् प्रत्ययः भवति इति सूत्रस्य तात्पर्यं करणीयम्। प्रश्नः भवति प्रथमान्तेषु कथनस्य किमपि प्रयोजनं भवेत्, अत्र किं प्रयोजनमस्ति? तत्र उच्यते तद् व्यतिरिक्तस्य वारणाय प्रथमा भिन्नस्य प्रयोगस्य वारणाय अर्थात् प्रथमान्तेभ्यः भिन्नाः यत्र कालसमयवेला शब्दाः वर्तन्ते तत्र तेषु उपदेषु सत्सु धातोः तुमुन् प्रत्ययः न भवेत्। यथा प्राप्त काले भुङ्क्ते, काले भुङ्क्ते तत्र कालशब्दः अत्र सप्तम्यन्तः प्रयुक्तः वर्तते। अतः भुज धातोः अत्र तुमुन् प्रत्ययः न भवति। अतः अत्र लट् लकारे सति भुङ्क्ते काले भुङ्क्ते इति वाक्यं भवति। प्रश्नः जायते तर्हि कालसमयवेलासु तुमुन् इत्यत्र प्रथमान्तेषु इति अतिरिक्तं पदं विशेषणत्वेन देयं वा सूत्रे? तेन सूत्रं स्यात् प्रथमान्तेषु कालसमयवेलासु तुमुन् इति सूत्रस्य रूपं स्यात्। तर्हि तत् करणीयं वा? भाष्यकारः कथयति तत्तर्हि न वक्तव्यं, तत्तर्हि वक्तव्यं न वक्तव्यं। कथं? प्रैषादिषु इति वर्तते, प्रैषादिषु अर्थेषु सत्सु तत्र अवश्यं प्रैषादिग्रहणम् अनुवर्त्यम्। अर्थात् प्रैषात् इसर्ग प्राप्त कालेषु तुमुन् इति सूत्रं पूर्वम् आगतम्। तो क्षमता प्रैषात् इसर्ग प्राप्त कालेषु तत्र कृत्याश्च इति सूत्रमस्ति। एतस्मात् सूत्रात् का प्रैषात् इसर्ग प्राप्त कालेषु इत्यंशः अनुवर्तते। तेन किमायातम्? तो तच्च अवश्यं प्रैषादिग्रहणम् अनुवर्त्यम्। तो प्रैषादिग्रहणम् अवश्यमेव अनुवर्तनं करणीयम्। तेन किं स्यात्? प्रथमान्तेषु इति हि उच्यमाने इहापि प्रसज्येत् कालः पचति भूतानि कालः संहरति प्रजाः अत्रापि स्यात्। किन्तु किं भवति अत्र? केवलं प्रथमान्तेषु इत्युक्ते अत्र स्यात् यतोहि तथा तत्र अयं प्रश्नः तस्मिन् सूत्रेपि अर्थात् प्रैषात् इसर्ग प्राप्त कालेषु कृत्याश्च इति सूत्रेपि अयं प्रश्नः समागतः आसीत्। तर्हि किं करणीयम् अत्र?
प्रथमान्तेषु करणीयं वा न वा करणीयम् उच्यते। अत्र यदा प्रैषाति सर्गप्राप्तकालेषु इत्यस्य अनुवर्तनं भवति तर्हि कालः पचति भूतानि कालः संहरति प्रजाः इति अयं प्रयोगः न तु तत्र प्रैषाति प्रैष इत्यर्थे न च अतिसर्गार्थे न च प्राप्तकालार्थे वर्तते इति कृत्वा अत्र न भवति। प्रथमान्तेषु इति कथनस्य आवश्यकता एव नास्ति, केवलम् इति एवं रूपेण अत्र चिन्तने एव तत्र स्यात्। अर्थात् तत्र काले भुङ्क्ते अत्रापि न तु अत्र प्रैषः इत्यर्थः वर्तते, न तु अतिसर्गः अर्थः वर्तते, न च तत्र प्राप्तकालः अर्थः वर्तते। फलतः यत्र प्रैषः इत्यर्थः, अतिसर्गः इत्यर्थः, प्राप्तकालः इत्यर्थः यत्र वाच्यः भवति तत्र काल शब्दस्य तत्र काल समय वेला एतेषां शब्दानां तत्र यदा यत्र स्थितिः वर्तते तेषु पदेषु सत्सु प्रैषादिषु अर्थेषु धातोः तुमन् प्रत्ययः भवति। एवं रूपेण एतस्य सूत्रस्य व्याख्यानं तत्र भाष्यदृष्ट्या सम्पद्यते। तो इत्थम् अस्मादेव सूत्रात् अत्र एतस्य तृतीयाध्यायस्य तृतीयपादस्यापि पूर्णता भवति। अग्रे तत्र चतुर्थपादस्य सूत्रं वर्तते धातु संबंधे प्रत्ययः। एतत् सूत्रम् अति महत्वपूर्णं वर्तते। एतस्य व्याख्यानविकय्यटः अतीव शोभनतया काशिकाकारः अतीव शोभनतया विदधाति। यद्यपि कैयटः अपि एतस्य व्याख्यानं करोति, तत्र तस्य सूत्रस्य व्याख्यानसमये कैयटमतमपि अयं जनः तत्र उपस्थापयिष्यति। साम्प्रतं तत्र काशिकादृष्ट्या एतस्य सूत्रस्य विचारः अस्माभिः विधीयते। धात्वर्थे इत्यत्र धातु शब्दः, धातु संबंधे प्रत्ययाः इति सूत्रे यह धातु शब्दः प्रयुज्यतः केवलं धातु वाचकः नास्ति, धात्वर्थे वर्तते। धात्वर्थ संबंधे इत्युक्ते तत्र अर्धातु संबंधे इत्यस्य अर्थः धातु संबंधे नाम धात्वर्थ संबंधे इति। अतएव एतस्य व्याख्यानं भवति धात्वर्थानां संबंधः धातु संबंधः अत्र विशेषण विशेष्य भावः वर्तते। अर्थात् धातुः अत्र विशेषणम् अर्थात् अत्र विशेष्यः अर्थ एवं रूपेण तत्र धात्वर्थानां संबंधः धातु संबंधः माने मध्यम पदरूपी समासः। तस्मिन् सति अयथा कालोक्ता अभिप्रत्ययाः साधवा भवन्ति। तस्मिन् सति धात्वर्थ संबंधे सति अयथा कालोक्तः, येषां तत्र कालस्य कथनं नास्ति। अयथा कालोक्तः, यथा कालोक्तः नहीं, अयथा कालोक्तः। कस्मिन्नपि काले तेषां तत्र विधानं भवितुमर्हति। यथा कालोक्तः अभिप्रत्ययाः साधवः भवन्ति। साधवः भवन्ति अर्थात् तेषु अर्थेषु ते प्रत्ययाः भवन्ति इत्यर्थः धात्वर संबंधस्य सत्त्वे। यथा अग्निष्टोम याजी अस्य पुत्रः जनिता। अग्निष्टोम याजी अस्य पुत्रः जनितः अत्र अस्य पुत्रः जनिता एवं रूपेण अत्र जन धातु अत्र त्रिच प्रत्ययः वर्तते। अग्निष्टोम याजी इत्यत्र णीनि प्रत्ययः वर्तते। कृतः कटः शो भविता, कृतः कटः शवो भविता अत्रापि तथैव प्रयोगः जातः। भावि कृत्यम् आसीत्, अत्र कृत्य प्रत्ययः भावि कृत्यम् आसीत्, अधुना न कृतं वर्तते। अग्निष्टोम याजी इति भूतकालः वर्तते। अग्निष्टोमः साम्प्रतं न अग्निष्टोमेन यजते, अत्र पूर्वं तत्र अग्निष्टोमेन तत्र यागं कृतवान् अस्माद्धेतोः स अग्निष्टोम याजी, अत्र भूते वर्तते। कृतः कटः शो भविता, अत्र तत्र भविष्यत्कालः गम्यते। जनिता इति भविष्यत्कालः, जनिता इत्यत्र भविष्यत्कालः वर्तते। तो एवं तत्र यतोहि
भविष्यत्कालः जन प्रादिर्धातोः त्रिच् प्रत्ययः नास्ति जनिता इत्युक्ते तत्र भविष्यत्कालः तत्र भूतः कालः भविष्यत्कालेन अभिसंबध्यमानः साधुर्भवति। तो तत्र भूतः कालः भविष्यत्कालेन अभिसंबध्यमानः साधु भवति। विशेषणं गुणत्वात् विशेषकालम् अनुरुध्यते। विशेषणं यद् भवति तद् गुणत्वात् अर्थात् गुणरूपतः प्रधानत्वात् विशेषकालम् अनुरुध्यते तेन विपर्ययः न भवति इत्यर्थः। एवम् अग्रे तत्र व्याख्यानं भवति एतस्य प्रत्ययाधिकारे पुनः प्रत्ययग्रहणम् अधात्वधिकार विहिताः अपि प्रत्ययाः तद्धिताः धातु संबंधे सति कालभेदे साधवः यथा स्युः। प्रत्यधिकारे पुनः प्रत्ययग्रहणे यद् वर्तते तत्र अधात्वधिकार विहिताः अर्थात् धातु इत्यधिकारे येषां विधानं नास्ति तेऽपि प्रत्ययाः तद्धिताः धातु संबंधे सति कालभेदे साधवः यथा स्युः। यथा गोमान् आसीत् गोमान् भविता गावः विद्यन्ते अस्य इति वर्तमान विहितः अत्र मतु प्रत्ययः वर्तते गोमान् आसीत् इति। भविता इति संबंधात् अतीते भविष्यति च साधुर्भवति। तो भविता इत्युक्ते गोमान् भविता गोमान् आसीत् इत्यनेन भूतकालः गोमान् भविता इत्यत्र भविष्यत्कालः गावः विद्यन्ते एवं रूपेण अत्र प्रयोगः वर्तते। अतः समर्थ अतीते भविष्यति च साधुर्भवति। एवं रूपेण एतस्य सूत्रस्य व्याख्यानं भगवता काशिकाकारेण विहितं वर्तते। अधुना भाष्यदृष्ट्या एतस्य विचारः भवति। भाष्यकारः एतस्मिन् विषये किं कथयति। भाष्यकारः कथयति प्रत्यय इति वर्तमाने पुनः प्रत्ययग्रहणं किमर्थम्। तात्पर्यं प्रत्ययः इति सूत्रं वर्तते। एतस्य तृतीयाध्यायस्य तत्सूत्रं प्रथमं सूत्रमस्ति। तो केवलं धातु संबंधे इत्येव सूत्रं करणीयमासीत्। धातु संबंधे प्रत्यय इत्येव अधिकारः अस्त्येव तेन धातु संबंधे के भवन्ति प्रत्ययः भवन्ति इति स्वयमेव तस्य प्रत्यय इत्यस्य अधिकारः संप्राप्ति स्यात्। पुनः यत् प्रत्ययाः इति बहुवचनत्वेन एतस्य ग्रहणं वर्तते तत्र तत्किमर्थम् इति प्रश्नः उदेति। एतस्मिन् विषये तत्र भाष्यकारः समाधानाति अधातु प्रत्ययानामपि धातु संबंधे साधुत्वं यथा स्यात्। अर्थात ये प्रत्ययाः धातुम् उद्दिश्य न विहिताः वर्तन्ते। एवं भूता के प्रत्ययाः भवन्ति ये धातु भिन्नं प्रकृतिम् उद्दिश्य विधीयन्ते। ते प्रत्ययान्ति तद्धित प्रत्ययाः। अतएव अत्र भाष्यकारः कथयति अधातु प्रत्ययानामपि धातु संबंधे साधुत्वं यथा गोमान् आसीत्। आसीत् इति क्रियापदं तत्र भूतकालस्य वर्तते। अतः अत्र गोमान् इति शब्देन भूतकाले विधानं भवति। अत्र मतु प्रत्ययस्य गो शब्दात् यथा गावः सन्ति अस्य इति गोमान् अत्र वस्तुतः वर्तमान काले गोमान् इति प्रयोगः भवति। तो गोमान् इति गावः सन्ति अस्य इति गोमान् इति भवति प्रयोगः। किन्तु अत्र गोमान् आसीत् इति प्रयोगः वर्तते। तत्र यः मतु प्रत्ययः स धातु संबन्धात् अत्र भूते भवति। यद्यपि सामान्य रूपेण केवलं कालस्य प्रतीतिः तत्र धातुः एव भवति। अतएव अत्र उक्तं वर्तते यथा वर्तमान क्रियावृत्तेर् धातुर्लट् स्यात्। वर्तमान काले या वर्तमान कालस्य वर्तमान काले
वृत्तः स्थितः यह धातुः वर्तमान काल वृत्ते धातोः वर्तमान काले वर्तमानात् धातोः यह धातुः यह कृततु यतो हि कालः तत्र व्यापारे भवति कालः व्यापारे भवति तत्र कर्तरि न भवति कर्मणि न भवति व्यापारे भवति कर्तृ कर्म क्रिया कालाः एते तत्र सन्ति तत्र यत्र यद्यपि कर्ता कर्म काल यद्यपि तत्र तिङ्गर्थाः एते सन्ति कर्तृकर्म क्रियाकालाः एते तत्र कर्तृकर्म संख्याकालाः एते तिङ्गर्थाः तत्र लिखितं वर्तते व्यापारस्तु तत्र कालस्तु व्यापारे विशेषणं कालः तत्र व्यापारे अन्वयति अतः अत्र अर्थात व्यापारस्य वाचकः धातुः अर्थात धातुना तस्य सम्बन्धः भवति न तु प्रातिपदिकेन किन्तु अत्र यः प्रत्ययः वर्तते मतुः प्रत्ययः तस्य मतुः प्रत्ययस्य विधानम् अत्र अनेन सूत्रेण धातु सम्बन्धे प्रत्यय इति सूत्रेण तस्य भूतार्थेपि विधानं भवति तेन गोमान् आसीत् इति प्रयोगः वर्तते एवमेव गोमान् भविता इत्यत्रापि यदा गावः सन्ति अस्य तत्र गावः भवितारः यस्य इस गोमान् भविता एवमेव गावः आसन् अस्य इति गोमान् आसीत् एवं रूपेण तस्य प्रयोगः भवति किन्तु तस्य तथा प्रयोगः न भवितुमर्हति अतः धातुसम्बन्धे प्रत्यय इति सूत्रं तत्र चरितार्थं भवति तेन गोमान् आसीत् गोमान् भविता इह पश्यामः भूतकालः भविष्यत्कालेन अभिसम्बध्यमानः भविष्यत्कालः सम्पद्यते भूतकालः भविष्यत्कालेन अभिसम्बध्यमानः भविष्यत्कालः सम्पद्यते इति अत्र दृश्यते कस्मान् न प्रयोग कुत्र अत्र गोमान् आसीत् गोमान् भविता एतस्मिन् प्रयोग विषये भूतकालः गोमान् आसीत् इत्यत्र तो भूतकालः भविष्यत्कालेन अभिसम्बध्यमानः तत्र गोमान् भविता इति अभिसम्बध्यमानः भविष्यत्कालः सम्पद्यते भविष्यत्कालत्वेन तस्य गणना भवति भविष्यत्कालः तत्र कस्मान्न भविष्यत्कालः भूतकालेन अभिसम्बध्यमानः भूतकालः सम्पद्यते इत्यपि प्रश्नः भवति अर्थात् एतस्य विपरीतं स्यात् यथा भविष्य तत्र भूतकालः भविष्यत्कालेन सम्बध्यमानः भविष्यत्कालः सम्पद्यते तथैव भविष्यत्कालः भूतकालेन सम्बध्यमानः भूतकालः कथं न सम्पद्यते इत्यपि प्रश्नः उदेति तस्मिन् विषये उच्यते धातु संबंधे प्रत्ययस्य यथा काल विधानात् सिद्धम् इति वार्तिकमायाति धातु संबंधे प्रत्ययस्य यथा काल विधानात् सिद्धम् किं तात्पर्यम् एतस्य वाक्यस्य वार्तिककारस्य धातु संबंधे प्रत्ययस्य यथा काल विधानात् सिद्धम् यथा काल विहितः एव एते प्रत्ययाः स्वेषु कालेषु प्रयुज्यन्ते तात्पर्य किम धातु संबंधे प्रत्यय से यथा काल विधानात् यथा काल विधान अर्थात काल विशेषे विधानं भवति यथा तत्र लङ् लकारस्य अनद्यतन भूते विधानं भवति लुट् लकारस्य अनद्यतन भूते अनद्यतन भविष्यति एव विधानं भवति तो दशम प्रत्ययस्य यथा काल विधानात् सिद्धं यस्मिन् यस्मिन् काले यस्य यस्य विधानं तस्मिन् काले तेषां विधानं सिद्ध्यति यथा काल विहिता एव एते प्रत्ययाः यथा काल विहिताः अर्थात कालम उद्दिश्य यत् कालः यः कालः वर्तते तं कालम उद्दिश्य तं कालं च अनतिक्रम्य एते प्रत्ययाः स्वेषु कालेषु प्रयुज्यन्ते भूतार्थे विहिताः कालः भूतं भूतार्थे प्रयुज्यन्ते भविष्यति काले विहिताः प्रत्ययाः तत्र भविष्यत् कालेषु प्रयुज्यन्ते कथं तर्हि कालान्वयत्वं गम्यते अर्थात कालस्य अन्वयः कथं भवति उच्यते उपपदस्य तु कालान्यत्वम्
उपपदस्य एतत् कालान्यत्वं भवति। उपपदस्य एतत् कालान्यत्वं भवति, कालस्य भिन्नता भवति। तर्हि कुतो नु खल्व एतत्, कथमत्र एवं रूपेण भवति? उच्यते अग्निष्टोमयाजी इति उपपदं भविष्यति, अग्निष्टोमयाजी इत्येतत् उपपदं भविष्यति इत्यस्य, अर्थात् अग्निष्टोमयाजी इत्युपपदं भवति भविष्यति, क्षमताम्, अग्निष्टोमयाजी इत्युपपदं भविष्यति। अग्निष्टोमयाजी इति यत् वाक्यम् अग्रे पूर्वं कथितमासीत्, यत् अग्निष्टोमयाजी तत्र अग्निष्टोमयाजी अत्र यत् प्रयोगः आसीत्, पूर्वं कथितः आसीत्, यत् तत्र अग्निष्टोमयाजी इति उपपदं भवति एवं रूपेण तत्र विधानम् आसीत्। तस्मिन् विषये एव अत्र स्वरूपम् आयाति। एवं एतस्य विषये अत्र चिन्तयति भाष्यकारः। अग्निष्टोमयाजी पदं भविष्यति, न पुनर्जनिता। अग्निष्टोमयाजी जनिता इत्यत्र पुत्रं जनिता इति प्रयोगः पूर्वं तत्र यथा काशिकाग्रन्थे कथितः आसीत्, यत् अग्निष्टोमयाजी अस्य पुत्रो जनिता एवं रूपेण प्रयोगः वर्तते। एतस्मिन् प्रयोगविषये अत्र भाष्यकारः सूचयति। अग्निष्टोमयाजी अस्य पुत्रो भविता इत्यत्र अग्निष्टोमयाजी इति उपपदं भवति, उपपदं भविष्यति, न पुनः जनिता, जनिता इति उपपदं न भविष्यति इत्यर्थः। तो एवं तर्हि अस्त्यादिभिर्योगे इति उक्तं वर्तते अत्र एतद् वार्तिकम्। तो अत्र अस्त्यादिभिर्योगे इत्यस्य किं तात्पर्यम्? अस्त्यादि विषयाः प्रत्ययाः साधवः इति वक्ष्यामि। अर्थात अस्त्यादि विषयाः प्रत्ययाः साधवः इति वक्ष्यामि इति कथयामि इत्यर्थः। प्रश्नः भवति, किं पुनः अस्त्यादयः सन्ति? यथा अत्र अस्त्यादि प्रयोगः वर्तन्ते, अस्ति भूजनयः, एवमपि यदा अस्त्यादीनामेव अस्त्यादिभिर्योगः तदा न ज्ञायते कः कस्य कालम अनुवर्तते। अर्थात अत्र यदि उक्तं के पुनः अस्त्यादयः, तो अस्ति भूजनयः, अर्थात अस् धातुः, भू धातुः, जनि प्रादुर्भावी धातुः, एवमपि यदा अस्त्यादीनाम एव अस्त्यादिभिर्योगः, अस्त्यादिभिर्योगः एव जायते, तदा न ज्ञायते कः कस्य कालम अनुवर्तते, कः कस्य कालस्य अनुवर्तनं विदधाति। भावि कृत्यम् आसीत्, कृत्यं भावि आसीत्, तत्रैव अत्र एवं प्रयोगः भवति भविष्यत्काले। तो भविष्यत्काले किमपि कृत्यं तत्र जायमानमेव भावि एव भवति इत्यर्थः। पुत्रो जनयिष्यमाणः आसीत् एवं रूपेण। एवं तर्हि वाक्यमेव एतत् जातीयकं प्रयुज्यते, अर्थात एवं रूपेण तत्र वाक्यस्य ही प्रयोगः भवति। अग्निष्टोमयाजी अस्य पुत्रः जनिता एवं रूपेण अत्र भवति। अग्निष्टोमयाजी इत्येतत् तस्मिन् भविता इत्यपि तत्र प्रयोगः भवति। एवं एतस्य विषये उक्तं वर्तते। अत्र पुनः शंका भवति, अग्निष्टोमयाजी इत्येतत् तस्मिन् भविता इत्येतस्मिन् भविता उच्यते, कस्मिन् भविता? तो यो अस्य पुत्रः जनिता, कदा? यदा अनेन अग्निष्टोमेन
इष्टम भवति। अर्थात अग्निष्टोम याजी इत्यत्र अग्निष्टोम अस्य पुत्रो जनिता इत्यस्य तात्पर्यं किम् आयाति? यदा अयं जनः अग्निष्टोमेन यागं कुरुते तदा एतस्य पुत्रः जनिता इति तात्पर्यं भवति। तो एवं रूपेण अतएव अत्र भाष्यकारेण कथितम् अग्निष्टोम याजिते तस्मिन् भविता कस्मिन् यः अस्य पुत्रः जनितः कदा यदा अनेन अग्निष्टोमेन इष्टं भवति। अर्थात अग्निष्टोमेन यागेन यदा यागं तत्र यजते तदा तस्य पुत्रः जनिता इति रूपेण एतस्य सूत्रस्य तात्पर्यं भगवता भाष्यकारेण विहितम्। एतस्यैव व्याख्यानेन अद्यतनं व्याख्यानं पूर्णतां याति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।